केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। सृष्टिस्रष्टुराद्या वहति विधिहुतं याह वीर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरिति या प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। सेनापतिः राजानमवलोक्य दृष्टदोषापि स्वामिनी मृगया केवलं गुणः एव संवृत्ता। मृगया दृष्टदोषा अपि स्वामिनी केवलं गुणे एव संवृत्ता। मृगया दृष्टदोषा अपि मृगया आखेटः मृगया दृष्टदोषा वर्तते। दृष्टदोषा दृष्टः दोषः यस्यां सा दृष्टदोषा। मृगयायां दोषाः सन्ति। हिंस्रजन्तूनां हननं मारणं क्लेश अनुभूतिः इति नानाविध दोषाः तत्र कथ्यन्ते। सुलभं कर्म न, सरलं कर्म न मृगया। अतः दृष्टदोषा ये तत्र मृगयायाम् आत्मानं व्यापारयन्ति ते मृगयायाः क्लेशं पश्यन्ति, जानन्ति। अतः मृगया दृष्टदोषा इति तु निर्णयः। किन्तु प्रकृतमृगयायां साम्प्रतं एषा मृगया राज्ञः दुष्यन्तस्य गुणे एव संवृत्ता। यद्यपि मृगयायाम् अस्ति दोषः, तथापि साम्प्रतं या मृगया वर्तते, यन्मृगयार्थं समागताः वयं, तत्र सा मृगया राज्ञः दुष्यन्तस्य गुणे एव संवृत्ता, गुणरूपेण परिवर्तिता। दृष्टदोषा मृगया न, दृष्टगुणा मृगया संवृत्ता शकुन्तलायाः प्राप्तेः। अतः देवः तथा हि देवः अनवरतधनुर्जास्फालनक्रूरपूर्वं रविकिरणसहिष्णु स्वेदलेशैरभिन्नम् अपचितमपि गात्रं व्यायतत्वादलक्ष्यं गिरिचर इव नागः प्राणसारं बिभर्ति। अनवरतधनुर्जास्फालनक्रूरपूर्वं रविकिरणसहिष्णु खेदलेशैः अभिन्नम् अपचितमपि गात्रं व्यायतत्वात् अलक्ष्यं गिरिचरः इव नागः प्राणसारं बिभर्ति। तथा हि देवः देवशब्दस्य अत्र अर्थः राजा इति। देवस्तु सुरे राज्ञै इति। देवशब्दस्य अर्थद्वयमस्ति, सुरः राजा इति। प्रकृतं प्रकरणवशात् देवशब्दस्य राजा इति अर्थः स्वीक्रियते। प्रकरणं राजानं प्रति खलु वदति सेनापतिः, अतः देवशब्दस्य राजा इत्यर्थः। सः राजा गिरिचरः नागः इव प्राणसारं बिभर्ति। गिरिचरः नागः इव प्राणसारं बिभर्ति। गिरिचरः नागः इत्युक्ते पर्वतप्रदेशे सञ्चारशीलः नागः हस्ती गजः इव प्राणसारं प्राणः बलम् इत्यर्थः। बलमेव सारः। बलसारं धरति, बली वर्तते। पर्वतम् अटन् एषः राजा
बली वर्तते। कथम अपचितमपि गात्रं व्यायतत्वात् अलक्ष्यम्। अपचितमपि गात्रं व्यायतत्वात् अलक्ष्यम्। अलक्ष्यं प्राणसारं गात्रं बिभर्ति इति। गात्रं बिभर्ति तत्र अन्वयः। गात्रं बिभर्ति। गिरिः गिरिचरः नागः इव प्राणसारं गात्रं बिभर्ति। प्राणसारम् इत्युक्ते बलयुक्तं। बलि गात्रं शरीरं। गात्रं वपुस्संहननं शरीरं वर्त्म विग्रहः। शरीरं वर्ष्म विग्रहः इति नाना पर्यायपदानि। तर्हि गात्रशब्दस्य शरीरमित्यर्थः। एषः राजा शरीरं बिभर्ति। कीदृशं शरीरं? प्राणसारं शरीरं। प्राणसारः इत्यस्य कोऽर्थः? बलयुक्तम् इत्यर्थः। बलयुक्तं शरीरं बिभर्ति। कथं बलयुक्तं? गिरिचरः नागः इव बलयुक्तं शरीरं बिभर्ति। तर्हि तत् शरीरं प्राणसारं शरीरं पुनः कीदृशम् इति विशेषणानि दत्तानि। अनवरतधनुर्जास्फालनक्रूरपूर्वम्। अनवरतं निरन्तरं। धनुर्जास्फालनं धनुषः ज्यायाः शिञ्जिन्याः आस्फालनेन क्रूरं कठिनं पूर्वं यस्य तत् कठिनपूर्वम्। अनवरत अस्ति वा श्लोकः अस्ति खलु? अनवरतज्यास्फालनेन क्रूरपूर्वं। पूर्वभागः यस्य शरीरस्य पूर्वभागः कठिनः जातः। निरन्तरज्यायाः आस्फालनेन पूर्वभागः कठिनः जातः। तादृशं शरीरं धरति। रविकिरणसहिष्णु सूर्यातपं सहते। सूर्यातपस्य सहनशीलं शरीरं। पुनः खेदलेशैरभिन्नं। खेदलेशाः खेदलेशाः किमस्ति? स्वेद स्वेद खलु? खेद नास्ति। स्वेदलेशैः स्वेदलेशैः स्वेदकणैः अभिन्नं युक्तम्। अपचितमपि क्षीणमपि व्यायतत्वात् अलक्ष्यं प्रकाण्डत्वात् अदृश्यमानम्। अदृश्यम् अथवा अलक्ष्यम् अज्ञायमानं गात्रं शरीरं बिभर्ति इति। अवगतं वा? न अवगतम्? अनवरतधनुर्जास्फालनक्रूरपूर्वं रविकिरणसहिष्णु स्वेदलेशैः अभिन्नम् अपचितमपि व्यायतत्वात् अलक्ष्यं प्राणसारं गात्रं गिरिचरः नागः इव बिभर्ति इति अन्वयः। गात्रमेव अत्र वर्णयति। गात्रस्य विशेषणानि बहूनि दत्तानि। कानि कानि सन्ति? तद्गात्रम् अनवरतधनुर्जास्फालनक्रूरपूर्वम्। अनवरतं नाम निरन्तरं। धनुर्जास्फालनम् इत्युक्ते धनुषि संयोजितं प्रान्तद्वये संयोजिता रज्जुः। रज्ज्वाः आस्फालनेन पूर्वं क्रूरपूर्वं। क्रूरः पूर्वः यस्य तत् क्रूरपूर्वम्। अनवरतम् अथवा एवं समासः करणीयः। धनुषः ज्या धनुर्ज्या। धनुर्ज्यायाः स्फालनं धनुर्ज्यायाः आस्फालनं धनुर्जास्फालनम्। अनवरतञ्च तत् धनुर्जास्फालनञ्च अनवरतधनुर्जास्फालनम्।
अनवरतधनुर्जास्थालनेन क्रूरः कठिनः पूर्वः नाम पूर्वभागः यस्य तत् अनवरतधनुर्जास्थालनक्रूरपूर्वं किं गात्रं निरन्तरधनुर्जास्थालनेन यस्य पुरोभागः कठिनः जातः तद् गात्रमस्ति, तादृशं गात्रमस्ति। पुनः गात्रं कीदृशं रविकिरणसहिष्णु, रविकिरणस्य सहिष्णुः, रविकिरणसहिष्णुः, सहिष्णु इत्युक्ते सहनं शीलम् अस्ति इति सहिष्णुः, ताच्छील्ये इष्णुच् खलु, इष्णुच् प्रत्ययः, सहनस्वभावः इत्यर्थः। रविकिरणसहिष्णु नपुंसकलिङ्गे, रविकिरणसहिष्णु सहिष्णुनि सहिष्णूनि, सहिष्णु किं भवति गात्रं। स्वेदलेशैरभिन्नं, स्वेदलेशैः, स्वेदानां लेशाः स्वेदलेशाः, तैः स्वेदलेशाः नाम स्वेदकणिकाः, स्वेदकणिकैः अभिन्नम् इत्युक्ते अमिश्रं, स्वेदकणिकैः रहितं, किं स्वेदकणिकैः रहितं गात्रं शरीरम्। अपचितमपि, अपचितम् इत्युक्ते क्षीणम्, उपचितम् इत्युक्ते पुष्टम्, उपचितं पुष्टम्, अपचितं क्षीणम्, क्षीणमपि। व्यायतत्वात् अलक्ष्यं, व्यायतत्वात् नाम वैशाल्यात्, शरीरस्य वैशाल्यं, वैशाल्यात् प्रकाण्डत्वात् अलक्ष्यं, किम् अलक्ष्यम् अपचितम्, अपचितत्वं, क्षीणता न लक्ष्यते, अलक्ष्यं। प्राणसारं बलयुक्तं, गिरिचरः नागः इव, बलयुक्तं गात्रं शरीरं, गिरिचरः नागः इव, पर्वतेषु सञ्चरणशीलः हस्ती गजः इव, एषः देवः राजा दुष्यन्तः बिभर्ति धरति इति। हस्ती गजः अपि, अरण्यगजः अपि क्षीणः चेदपि न लक्ष्यते, तस्य शरीरस्य वैशाल्यं तत्र कारणं। तथा एषः क्षीणोपि मृगयया न लक्ष्यते इति तस्य शरीरं वर्णितमस्ति। उपेत्य, इदानीं राज्ञः समीपमागत्य सेनापतिः जयतु स्वामी गृहीतश्वापदम् अरण्यम्, गृहीतानि श्वापतानि यस्मिन् तत् गृहीतश्वापदम्, अरण्यम् इत्यस्य विशेषणं। यस्मिन् अरण्ये विद्यमानानि श्वापदानि हिंस्रजन्तवः गृहीतानि तदरण्यं गृहीतश्वापदम्। मृगया किमर्थं क्रियते? हिंस्रजन्तूनां निग्रहाय। अरण्यम् आगतैः अस्माभिः हिंस्रजन्तवः निगृहीताः इति निवेदितवान्, सेनापतिः खलु सः, निवेदितवान् राजानं प्रति। किमत्र अवस्थीयते? कार्यं सम्पन्नं, किमत्र अवस्थीयते? किमर्थम् इतः परम् अत्र अवस्थानं, गम्यतां, प्रति गम्यताम् इति सेनापतिः राजानं वदति। राजा मन्दोत्साहः कृतोऽस्मि मृगयापवादिना माढव्येन, मृगयापवादिना माढव्येन मन्दोत्साहः कृतोऽस्मि। अरे एषः माढव्यः, माढव्यो नाम, माढव्य इति तस्य नाम विदूषकस्य, राज्ञः मित्रं विदूषकः तस्य नाम भवति माढव्यः इति। एतेन माढव्येन मृगयापवादिना माढव्येन, अरे मृगयायाः अपवादमेव, मृगयायाः अपवादी अस्ति एषः, अनफिट् इत्यर्थः। मृगयायाः विषये इच्छा एव अस्य नास्ति, अतः मृगया अपवादी एषः।
मृगयापवादिना एतेन माडव्येन अहं मन्दोत्साहः कृतोऽस्मि। मन्दोत्साहः क्षीणोत्साहः, उत्साहरहितः अल्पोत्साहः कृतः अस्मि। मन्दः उत्साहः यस्य सः मन्दोत्साहः। अहं मन्दोत्साहः कृतोऽस्मि। केन? माढव्येन। कीदृशेन माढव्येन? मृगयापवादिना। सः स्वयं मृगयां नेच्छति, अतः सः किम् अकरोत्? मम उत्साहमपि नाशितवान्। सेनापतिः जनान्तिकं सखे स्थिरप्रतिबन्धो भव। अहं तावत् स्वामिनश्चित्तवृत्तिम् अनुवर्तिष्ये। प्रकाशं प्रलपतु एषः वैधवेयः ननु प्रभुरेव निदर्शनम्। सः सेनापतिः माढव्यं प्रति सखे स्थिरप्रतिबन्धो भव। त्वं स्थिरप्रतिबन्धो भव। नूनं निश्चयेन स्थिरतया प्रतिबन्धो भव, प्रतिबन्धको भव। मृगयायाम् उत्साहं न जनयतु। राज्ञः विषयम् अहं पश्यामि इति जनान्तिकं कथयति। जनान्तिकम् इत्युक्ते परस्परसम्भाषणं। राजा तु न शृणोति। माढव्यः विदूषकः, एषः सेनापतिः, द्वयोः मध्ये सम्भाषणं। राजा किम् अवोचत्? अरे, एषः माढव्यः मम उत्साहमपि भञ्जितवान् इत्युक्तवान्। सेनापतिः तदा किं वदति? ओ, सम्यगेव कृतवान् भवान् माढव्यः। भवान् स्थिरप्रतिबन्धो भव। प्रतिबन्धकः एव, मृगयायाः प्रतिबन्धकः एव तिष्ठतु। राज्ञः विषयम् अहं पश्यामि। अहं तावत् स्वामिनः चित्तवृत्तिम् अनुवर्तिष्ये। स्वामिनः मनोधर्मम् अहं अनुसरामि। प्रकाशं प्रलपतु एषः वैधवेयः। राजानं वदति, एषः वैधवेयः प्रलपतु। वैधवेयः इति भर्त्सनार्थे। एषः धूर्तः माढव्यः प्रलपतु नाम किमपि प्रलपतु मृगया विषये। ननु प्रभुरेव निदर्शनम्। अत्र प्रभुरेव प्रमाणं, राजा एव प्रमाणं। माढव्यः किमपि वदति इति तत्र चिन्ता न कर्तव्या। किमपि वा वदतु सः, राजा भवान् अत्र प्रमाणं। मेदश्छेदकृशोदरं लघुभवत्युत्थानयोग्यं वपुः सत्त्वानामपि लक्ष्यते विकृतिमच्चित्तं भयक्रोधयोः। उत्कर्षः स च धन्विनां यदिशवः सिद्ध्यन्ति लक्ष्ये चले मिथ्यैव व्यसनं वदन्ति मृगयाम् ईदृग्विनोदः कुतः। मृगया कथं मनोज्ञा क्रिया। मृगया मिथ्या व्यसनम् इति वदन्ति, किन्तु धनुर्धारिणः वीराः क्षत्रियाः ये भवन्ति तेषां मृगया एकः महान् विनोदः। एतादृशः विनोदः कुत्र लभ्यते भो? अन्यत्र कुत्रापि लभ्यते वा एतादृशः विनोदः? वीराः क्षत्रियाः राजानः विनोदं प्राप्नुयुः। प्राप्तुं कः उपायः? मृगया एव उपायः। पराक्रमः अपि प्रदर्शितः भवति, तेन काचित् क्रीडा अपि क्रीडिता भवति, बाणप्रयोगनैपुणी अपि आसादिता भवति, परिष्कृता भवति, वीरत्वमपि प्रकटितं भवति। एतादृशः अवसरः अन्यत्र कुत्र लभ्यते? क्रीडा भवतु, आनन्दः प्राप्यतां, वीरत्वं प्रकटितं भवतु, विनोदः भवतु इति धिया मनुष्याणाम् उपरि बाणप्रयोगः कर्तुं शक्यते वा? न शक्यते। शक्यते कदा? यदि शत्रवः आक्रमणं कुर्वन्ति तदा सति अवसरे
कर्तुं शक्यते, किन्तु सः विनोदार्थं न, क्रीडार्थं न, विनोदार्थं क्रीडार्थं राज्ञाम् अन्यत्र कः अवसरः लभ्यते? राज्ञां, बालानां न, राज्ञां। राजा मम अद्य विनोदः मया करणीयः, अहं किमपि न करोमि, एकं चलच्चित्रं पश्यामि इति उपवेष्टुं शक्नोति? न शक्नोति। सः अस्वतन्त्रः, राजा अस्वतन्त्रः भवति, निरन्तरं तस्य कार्याणि भवन्ति। अस्य प्रजाक्षेमः प्रतिदिनं प्रजानाम् अस्मिन् प्रदेशं गत्वा तत्रत्य स्थितिं सः पश्येत्, पुनः वृद्ध्यर्थं तस्य अभिवृद्ध्यर्थं चिन्तयेत्। राज्यस्य विस्तारः कर्तव्यः इति सः तदर्थं चिन्तनं कुर्यात्। पुनः विस्तारार्थम् अन्येषां राज्ञाम् उपरि आक्रमणं कुर्यात्। शत्रवः आक्रामन्ति चेत् तेषां निग्रहं कुर्यात्। कुत्र समयः लभ्यते? निरन्तरम् एतादृशकार्याणि एव कर्तव्यानि भवन्ति। एषः राजा यथा चिन्तयति तथा अन्येपि राजानः तथैव चिन्तयन्ति खलु। तर्हि निरन्तरं सङ्घर्षविषये चिन्तनीयं भवति, राज्यविस्तारविषये चिन्तनीयं भवति, प्रजासंरक्षणविषये चिन्तनीयं भवति। केवलं चिन्तनीयमेव न, कार्यं कारणीयं भवति। समयः न भवति राज्ञः। अस्वतन्त्रः राजा सर्वदा। अतः विनोदार्थम् अन्यत् किमपि नास्ति राज्ञः। विनोदार्थम् अयमेव अवसरः। अरण्यं प्रति सैन्यसमेतः अरण्यं गच्छेत्, हिंस्रजन्तूनां हननं कुर्यात्। सुलभं नास्ति राज्ञः जीवितं। स्वातन्त्र्यं नास्ति। यत्र स्वातन्त्र्यं नास्ति तत्र किं सौलभ्यं, किं सौख्यं? स्वातन्त्र्यमपेक्षते। राज्ञः तथा स्वातन्त्र्यं नास्ति। अहमद्य 7 एव सायङ्काले भुक्त्वा झटिति शयनं करोमि इति राजा तथा चिन्तयितुं न शक्यते। तस्य दिनचर्या भवति, राजचर्या इति। तदनुसारमेव सः जीवेत्। तदनुसारमेव सर्वे सेवकाः तिष्ठन्ति। राज्ञः 9 भोजनमिति निर्दिष्टं चेत् 9 परिचारकाः तत्सज्जतार्थं 10 जनाः भवन्ति। भोजनात् परं तं शयनागारं नेतुं पुनः 10 जनाः भवन्ति। 9:30 तत्र शयनागारे तस्य शयनार्थं विद्युज्ज्वालनम् इत्यादि कर्मणा कर्तुं तत्र 10 जनाः भवन्ति। 7:30 इतः शयनं करोति चेत् अव्यवस्था भवति। कः किं वा कुर्यात् खलु। उदाहरणार्थम् अवोचम्, अस्वातन्त्र्यं कीदृशम् इत्युक्ते बहवः परिचारकाः भवन्ति चेदपि क्लेशः खलु। स्वातन्त्र्यस्य आधिक्यं। यः कोऽपि न भवति, एषः एकाकी, तर्हि स्वतन्त्रः सः। प्रजा स्वतन्त्रः भवति खलु। ब्रह्मचारी स्वतन्त्रः भवति, गृहस्थः अस्वतन्त्रः भवति, सन्यासी अस्वतन्त्रः, सन्यासी नाम पीठाधिपतिः अस्वतन्त्रः भवति। एवं तस्य धर्मस्य पालनार्थं सः पालनविषये सः स्वतन्त्रः इत्युच्यते। अतः राजा अत्र मृगयाम् इच्छति। राजानः तदर्थमेव तदा मृगयार्थं, विनोदार्थं, तत्र किञ्चित् रिफ्रेश् इति कथ्यते खलु, आनन्दः लभ्यते। अतः सेनापतिः कथयति, अत्र मृगयायां महान् आनन्दः लभ्यते। मेदश्चेदकृशोदरं लघुभवत्युत्थानयोग्यं वपुः, सत्त्वानामपि लक्ष्यते विकृतिमच्चित्तं भयक्रोधयोः। शरीरस्य स्थौल्यं द्रवति भो मृगयाकरणे इति। मृगयाकरणेन शरीरस्य स्थौल्यं द्रवति, स्लिम भवति इत्यर्थः। मेदश्छेदकृशोदरं, मेदश्छेदं
मेधः इत्युक्ते फ्याट्, मेधसः द्रवः, मेधसः जीर्णता भवति मृगयया। कृशोदरम् उदरभागः, उदरः एवं भवति, अधः भूमिः एव न दृश्यते। तथा लम्बोदरः भवति चेत् तस्य उदरस्य कृशता सम्पादनं कथं करणीयं? मृगयया राज्ञां, सोऽपि कश्चन व्यायामः। अतः मेधश्चेदकृशोदरं लघु भवति, उत्थानयोग्यं वपुः, शरीरं बहु सुलभतया उत्थानयोग्यं भवति, लैट् वेट् इत्यर्थः, उत्थानयोग्यं भवति। सत्त्वानामपि लक्ष्यते विकृतिमच्चित्तं भयक्रोधयोः, भयक्रोधयोः, सत्त्वानाम् अपि भयक्रोधयोः विकृतिमच्चित्तं लक्ष्यते। सत्त्वानाम्, अरण्यवासिनां प्राणिनामपि भयस्य क्रोधस्य च दर्शनं भवति खलु। केचन प्राणिनः भीताः भवन्ति, अन्ये केचन क्रुद्धाः भवन्ति, हरिणादयः भीताः भवन्ति आक्रमणवेलायां, सिंहादयः अन्ये मृगाः क्रुद्धाः भवन्ति। एवं क्रोध भयक्रोधयोः विकृतिमत् चित्तं लक्ष्यते। केषां? सत्त्वानां, सत्त्वानि प्राणिनः, अरण्यप्राणिनः, प्राणिनाम् अपि एतद् लक्ष्यते। नो चेत् न ज्ञायते कः प्राणी क्रुद्धो भवति, कः भीतः भवति, कस्य वा किं मृदु, कः वा मृदुः भवति प्राणी, कः वा उग्रः भवति, न ज्ञायते। तद् मृगयया ज्ञायते। उत्कर्षस्य च धन्विनां यदि शवः सिद्ध्यन्ति लक्ष्ये चले। धन्विनां, वीराणां, क्षत्रियाणां, धनुर्धारिणां इषवः लक्ष्ये चले लक्ष्ये सिद्ध्यन्ति। इषवः चले लक्ष्ये सिद्ध्यन्ति नाम लक्ष्यं चलदस्ति चेत् कथं बाणप्रयोगः करणीयः इति अभ्यासः भवति। धन्विनां, वीराणां, क्षत्रियाणां चलं लक्ष्यमित्युक्ते किं? सत्त्वानि धावन्ति भवन्ति, प्राणिनः धावन्तः भवन्ति, तदा कुत्र लक्ष्यं स्थापनीयम् इति ज्ञानं क्षत्रियाणाम् अत्र भवति। प्राक्टिकल्, एतत् प्राक्टिकल् लेसन्, अत्र अभ्यासः भवति। स्थितस्य एकत्रैव अचलस्य पदार्थस्य लक्ष्यीकरणं तु सुलभं, किन्तु चलस्य प्राणिनः लक्ष्यीकरणं दुश्शकं भवति। अत्र तु तदेव कर्तव्यं पुनः पुनः इति कृत्वा तस्य अभ्यासः भवति। शत्रूणाम् उपरि आक्रमणवेलायाम् अत्र कृतः अभ्यासः फलप्रदो भवति। तस्मात् अयं धन्विनां कश्चन उत्कर्षः। तर्हि मृगया इति व्यसनम् इति कः वदति भो? किसने बताया? ये मृगया बेवकूफ़ चीज़ है, ये मृगया क्या है? व्यसनम को क्या कहते हैं? जुगारी, जुगारी, जुगारी व्यसन कहते हैं ना। एडिक्शन, एडिक्शन हिंद्यां किम् उच्यते? एडिक्शन इति व्यसनं हिंद्यां किम् उच्यते? दुर्व्यसनम् इति उच्यते। दुर्व्यसनं जुवारी खलु, जुवारी। मृगया जुवारी इति केन उक्तं भो? व्यसनं न एतत्, व्यसनम् इति मिथ्या, अनृतमेव तत्। किमर्थम्? ईदृग्विनोदः मृगयाम् ईदृग्विनोदः कुतः? एतादृशः विनोदः अन्यस्मात् कस्मात् आयाति? न कस्मात् आयाति, मृगयातः एव आयाति। अतः मृगयां व्यसनम् इति मिथ्यैव वदन्ति, तत् न समीचीनम् इति तस्य आशयः। अस्य व्याकरणविशेषादिकम्
अग्रिमकक्षायाम् अवलोकयामः। पूर्वस्मिन् पद्ये छन्दः अनवरतधनुर्जास्फालन्ति तत्र मालिनी वृत्तमस्ति। मालिनी वृत्तम् अस्तु। भाषा संस्कृतम् अतुलभाषा संस्कृतम् सुकृति जनहृदि परिलसित शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनोहर